श्रीमद्भागवत चतुर्थ स्कंध अथ सप्तमोध्याय। मैत्रेय उवाच इत्यजेनानुनीतेन भवेन परितुष्यता अभ्यधायि महाबाहो प्रहस्य श्रूयतामिति। श्रीमहादेव उवाच नाघं प्रजेशबालानां वर्णयेनानुचिन्तये देवमायाभिभूतानां दण्डस्तत्र धृतो मया प्रजापतिर्दग्धशीर्ष्णो भवत्वजमुखं शिरः मित्रस्य चक्षुषे क्षेत भागं स्वंबर्हिशो भगः पूषा तु यजमानस्य दद्भिर्जक्षतु पिष्टभुक् देवः प्रकृतसर्वाङ्गा येम उच्छेषणं ददुः। बाहुभ्यामश्विनोः पूष्णो हस्ताभ्यां कृतबाहवः भवन्त्वध्वर्यवश्चान्ये वस्तश्मश्रुर्भृगुर्भवेत्। मैत्रेय उवाच तदा सर्वाणि भूतानि श्रुत्वा मीढुष्टमोदितं परितुष्टात्मभिस्तात साधु साध्वित्यथा ब्रुवन् ततो मीढ्वांसमामन्त्र्य शूनासीरः सहर्षिभिः भूयस्तद्देवयजनं समीढ्वद्वेधसो ययुः। विधाय कार्त्स्न्येन च तद्यदाह भगवान् भवः सन्दधुः कस्य कायेन सवनीय पशुः शिरः सन्धीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्यः सुप्त इवोत्तस्थौ ददृशे चाग्रतो मृडं तदा वृषध्वजद्वेष कलिलात्मा प्रजापतिः शिवावलोकादभवच्छरद्रद इवामलः भवस्तवाय कृतधिर्नाशक्नोदनुरागतः औत्कण्ठ्याद्बाष्पकलया सम्परेतांसुतं स्मरन् कृच्छ्रात् संस्तभ्य च मनः प्रेमविह्वलितः सुधीः शशंस निर्व्यलीकेन भावेनेशं प्रजापतिः। दक्ष उवाच भूयाननुग्रह अहो भवता कृतो मे दण्डस्त्वया मयि भृतो यदपि प्रलब्धः न ब्रह्म बंधुषु च वां भगवन्नवज्ञा तुभ्यं हरेश्च कुत एव धृतव्रतेषु विद्या तपोव्रतधरान् मुखतस्म विप्रान् ब्रह्मात्मतत्त्वमवितुं प्रथमं त्वमस्राक् तद्ब्राह्मणान् परम सर्वविपत्सुपासी पालः पशूनिव विभो प्रगृहीत दण्डः योऽसौ मया विदिततत्त्वदृशा सभायां क्षिप्तो दुरुक्तिविशिखैरगणय्यमतन्माम् अर्वाक्पतन्तमर्हत्तमनिन्दयापाद् दृष्ट्यार्द्रया स भगवान् स्वकृतेन तुष्येत्। मैत्रेय उवाच क्षमाप्यैवंसमिढ्वांसं ब्रह्मणा चानुमन्त्रितः कर्मसन्तानयामास सोपाध्यायर्त्विगादिभिः वैष्णवं यज्ञसन्तत्यै त्रिकपालं द्विजोत्तमः पुरोडाशं निरपवन् वीरसंसर्गशुद्धये अध्वर्यूणात्तहविषा यजमानो विशाम्पते धिया विशुद्धया दध्यौ तथा प्रादुरभुद्धरिः। तदा स्वप्रभया तेषां द्योतयन्त्यादिशो दश मुष्णौस्तेज उपानीतस्तार्क्ष्येण स्तोत्रवाजिना श्यामो हिरण्यरशनोर्ककिरीटजुष्टो नीलालकभ्रमरमण्डितकुण्डलास्यः कंवब्जचक्रशरचापगदासि चर्म व्यग्रैर्हिरण्मयभुजैरिव कर्णिकारः वक्ष्यस्यधिश्रितवधुर्नवमाल्युदारहासावलोककलया रमयंश्च विश्वम् पार्श्वभ्रमद्व्यजनचामरराजहंसः श्वेतातपत्रशिशिनोपरिरज्यमानः तमुपागतमालक्ष्य सर्वे सुरगणादयः प्रणेमुः सहसोत्थाय ब्रह्मेन्द्रत्र्यक्ष्यनायकः तत्तेजसा हतरुचः सन्नजिह्वाः ससाध्वसः मूर्ध्ना धृताञ्जलिपुटा उपतस्थुरधोक्षजम् अप्यर्वाग्वृत्तयो यस्य महित्वात्मभुवादयः
यथामति गृणन्ति स्म कृतानुग्रह विग्रहं दक्षो गृहीतार्हणसादनोत्तमं यज्ञेश्वरं विश्वसुजां परं गुरुं सुनन्दनन्दाद्यनुगैर्वृतं मुदा गृणन् प्रपेदे प्रयतः कृताञ्जलिः दक्ष उवाच शुद्धं स्वधाम्न्युपरताखिलबुद्ध्यवस्थं चिन्मात्रमेकमभयं प्रतिषिध्य मायां तिष्ठंस्तयैव पुरुषत्वमुपेत्य तस्यामास्ते भवान् परिशुद्ध इवात्मतन्त्रः ऋत्विज उचुः तत्त्वन्नते वयमनञ्जनरुद्रपाशात् कर्मण्यवग्रहधियो भगवन् विदामः धर्मोपलक्षणमिदं त्रिवृदध्वराख्यं ज्ञातं यदर्थमधिदैवमदोव्यवस्था सदस्या उचुः उत्पत्त्यध्वन्यशरण उरुक्लेशदुर्गेन्तकोग्रव्यालान्विष्टे विषयमृगतृष्यात्मगेहोरुभारः द्वन्द्वश्वभ्रे खलमृगभये शोकदावेग्न्यसार्थः पादौ कस्ते शरणदकदा याति कामोपसृष्टः रुद्र उवाच तव वरदवराङ्घ्रावाशिषेहाखिलार्थे यपि मुनिभिरसक्तैरादरेणार्हणीये यदि रचितधियं मा विद्यलोकोपविद्धं जपति न गणये तत्त्वत्परानुग्रहेण भृगुरुवाच यन्मायया गहनया पहृतात्मबोधा ब्रह्मादयस्तनुभृतस्तमसि स्वपन्तः नात्मन्श्रितं तव विदन्त्यधुनापि तत्त्वं सोऽयं प्रसीदतु भवान् प्रणतात्मबन्धुः ब्रह्मोवाच नैतत्स्वरूपं भवतोऽसौ पदार्थभेदग्रहैः पुरुषो यावदीक्षेत ज्ञानस्य चार्थस्य गुणस्य चाश्रयो मायामयाद्व्यतिरिक्तो यतस्त्वम् इन्द्र उवाच इदमप्यच्युतविश्वभावनं वपुरानन्दकरं मनोदृशाम् सुरविद्विक्षपणैरुदायुधैर्भुजदण्डैरुपपन्नमष्टभिः पत्न्य उचुः यज्ञोऽयं तव यजनायकेन सृष्टो विध्वस्तः पशुपतिनाद्य दक्षकोपात् तन्नस्त्वं शवशयनाभशान्तमेधं यज्ञात्मन्नलिनरुचादृशा पुनीः ऋषय उचुः अनन्वितन्ते भगवन् विचेष्टितं यदात्मनाचरसि हि कर्म नाज्यसे विभूतये यत उपसेदुरीश्वरीं न मन्यते स्वयमनुवर्ततिं भवान् सिद्धा उचुः अयं त्वत्कथामृष्टपीयूषनद्यां मनोवारणः क्लेशदावाग्निदग्धः तृषार्तोऽवगाढो न सस्मारदावं न निष्क्रामति ब्रह्मसम्पन्नवन्नः यजमान्युवाच स्वागतन्ते प्रसिदेश तुभ्यन्नमः श्रीनिवासश्रियाकान्तयात्राहिनः त्वामृतेऽधीशनाङ्गैर्मखशोभते शीर्षहीनः कबन्धो यथा पूरुषः लोकपाला उचुः दृष्टः किन्नो दृग्भिरसद्ग्रहैस्त्वं प्रत्यग्द्रष्टा दृश्यते येन दृश्यं माया येषा भवदीया हि भूमन् यस्त्वं षष्ठः पञ्चभिर्भासि भूतैः योगेश्वरा उचुः प्रेयान्नतेऽन्योऽस्त्यमुतस्त्वयि प्रभो विश्वात्मनि क्षिन्न पृथग्य आत्मनः अथापि भक्त्येष तयोपधावतामनन्यवृत्त्यानुगृहाण वत्सल जगदुद्भवस्थितिलयेषु दैवतो
बहुविद्यमानगुणयात्ममायया रचितात्मभेदमतये स्वसंस्थया विनिवर्तितब्रह्मगुणात्मने नमः। ब्रह्मोवाच नमस्ते श्रितसत्त्वाय धर्मादीनां च सूतये निर्गुणाय च यत्काष्ठां नाहं वेदापरेऽपि च। अग्निरुवाच यत्तेजसाहं सुसमिद्धतेजा हव्यं वहेस्वध्वर आज्यसिक्तं तं यज्ञियं पञ्चविधं च पञ्चभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञम्। देवा उचुः पुरा कल्पापाये स्वकृतमुदरीकृत्य विकृतं त्वमेवाद्यस्तस्मिन् सलिल उरगेन्द्राधिशयने पुमान् शेषे सिद्धैर्हृदि विमृशिताध्यात्मपदविः स एवाद्याक्ष्णोर्यः पथिचरसि भृत्यानवसिनः। गन्धर्वा उचुः अंशांशास्ते देवमरिच्यादय एते ब्रह्मेन्द्राद्या देवगणा रुद्रपुरोगः क्रीडाभाण्डं विश्वमिदं यस्य विभूमन् तस्मै नित्यं नाथ नमस्ते करवाम। विद्याधरा उचुः त्वन्माययार्थमभिपद्य कलेवरेऽस्मिन् कृत्वा ममाहमिति दुर्मतिरुत्पथैस्वैः क्षिप्तोऽप्यसद्विषयलालस आत्ममोहं युष्मत्कथामृतनिषेवक उद्व्युदस्येत्। ब्राह्मणा उचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयं त्वं हि मन्त्रः समिद्दर्भपात्राणि च त्वं सदस्यर्त्विजो दम्पती देवता अग्निहोत्रं स्वधा सोम आज्यं पशुः त्वं पुरा गाम्रसाया महासूकरो दंश्रया पद्मिनीं वारणेन्द्रो यथा स्तूयमानो नदं लीलया योगिभिर्युज्जहर्थत्रैगात्रयज्ञक्रतुः सप्रसीदत्वमस्माकमाकाङ्क्षतां दर्शनन्ते परिभ्रष्टसत्कर्मणां कीर्त्यमाने नृभिर्नाम्नि यज्ञेशते यज्ञविघ्नाः क्षयन् यान्ति तस्मै नमः। मैत्रेय उवाच इति दक्षः कविर्यज्ञं भद्ररुद्रावमर्शितं कीर्त्यमाने ऋषिकेशे सन्निन्ये यज्ञभावने भगवान् स्वेन भागेन सर्वात्मा सर्वभागभुक् दक्षं बभाष आभाष्य प्रियमाण इवानघ। श्रीभगवानुवाच अहं ब्रह्मा च शर्वश्च जगतः कारणं परम् आत्मेश्वर उपद्रष्टा स्वयं दृगविशेषणः आत्ममायां समाविश्य सोऽहं गुणमयीं द्विज सृजन् रक्षन् हरन् विश्वं दध्रे संज्ञां क्रियोचितां तस्मिन् ब्रह्मण्यद्वितीये केवले परमात्मनि ब्रह्मरुद्रौ च भूतानि भेदेनाग्न्योऽनुपश्यति यथा पुमान्न स्वांगेषु शिरः पाण्यादिषु क्वचित् पारक्यबुद्धिं कुरुते एवं भूतेषु मत्परः त्रयाणामेकभावानां यो न पश्यति वैभिदां सर्वभूतात्मनां ब्रह्मन् सशान्तिमधिगच्छति। मैत्रेय उवाच एवं भगवतादिष्टः प्रजापतिपतिर्हरिम् अर्चित्वा क्रतुना स्वेन देवानुभयतो यजत् रुद्रं च स्वेन भागेन युपाधावत्समाहितः कर्मणोदवसानेन सोमपानितरानपि उदवस्य सहर्त्विग्भिः सस्नाववभृथं ततः तस्माऽप्यनुभावेन स्वेनैवावाप्तराधसे धर्म एव मतिं दत्त्वा त्रिदशास्ते दिवं ययुः एवं दाक्षायणी हित्वा सती पूर्वकलेवरम् जज्ञे हिमवतक्षेत्रे मेनायामिति शुश्रुम तमेव दयितं भूय आवृङ्क्ते पतिमम्बिका अनन्यभावैकगतिं शक्तिः सुप्तेव पूरुषम् एतद्भगवतः शम्भो कर्मदक्षाध्वरद्रुहः
श्रुतं भागवताच्छिष्यादुद्धवान्मे बृहस्पतेः इदं पवित्रं परमीशचेष्टितं यशस्यमायुष्यमघौघमर्षणं यो नित्यदा कर्ण्यनरोनु कीर्तयेद् धुनोत्यघं कौरवभक्तिभावतः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे दक्षयज्ञसन्धानन्नाम सप्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु।